ॐ विनायक रामकृष्णं वराहपदरायस्य नमो नमः। नीलाञ्चलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वती व्यासं ततो जयमुदीरये। मूकं करोति वाचालं पङ्गुलङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। ॐ गुरु ब्रह्मा गुरुविष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। गजाननं भूतगणाधिसेवितं कपित्थफलं चारुभक्षणम् उमासुतं सुखविनाशकारकं नमामि विघ्नेश्वरं पादपङ्कजम्। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। अहम मूढ़हम आनंदप्रधानः सर्वजनेभ्यो मम हृदमन्दिरात् मम हृदप्रदेशात् नमो नमः करोमि। अद्य अहं परीक्षित महाराज परीक्षित जन्म विषये अर्थात उत्तरा च अभिमन्यु सुत परीक्षितस्य विषये जन्म विषये किंचित संभाषणं करणार्थम् अभिप्रायः करोमि। यदा कौरव च पांडव मध्ये
अष्टादश दिनाः अष्टादश दिनव्यापी महाभारतयुद्धः सूत्रपात अभवत्। अधर्मपक्षे कौरवाः सन्ति, धर्मपक्षे पाण्डवाः सन्ति। भवतः सर्वे जानाति यदा अधर्मस्य ग्लानिः भवति तदा धर्मस्य पुनः स्थापनाय भगवान् परमेश्वरः जन्मलाभं करोति। कारणं धर्मस्य रक्षा करणार्थं परमात्मा स्वयं अवतारं ग्रहणं करोति। अतः धर्मपक्षे पाण्डवाः आसीत्, अतः धर्मस्य विजयलाभः अभवत्। यदा महाभारत युद्ध अष्ट दिनव्यापी अभवत्, शशान्ते शेषदिनान्ते दिन अष्टादश दिनस्य मध्यभागे अभिमानी दुर्योधनः व्यास सरोवरे आत्मगोपनम् अकरोत्। कारणं तस्य सर्वभ्राताः, तस्य सर्वबान्धवाः, तस्य सर्व पुत्राः अयं महाभारतयुद्धे प्राणं विसर्जनम् अकुर्वन्। तस्य केवलं कृपाचार्यः च तस्य गुरुपुत्र, अन्यपक्षे तस्य बान्धवाः अस्वस्थमाः आसीत्, परन्तु ते तस्य समीपे आसीत्, ते अन्यत्र सन्ति। व्यास सरोवरे स्वयं जीवनं रक्षार्थम् अभिमानी दुर्योधनः आत्मगोपनं करोति। एतत् संवादः ज्ञात्वा पाण्डवाः तत्र आगच्छन्ति। महाबली भीमः तं युद्धं करणार्थम् अवदत्। ततः युद्धार्थम् अभिमानी तत्र जलात् भूमिपरि आगत्य उभय मध्ये अर्थात् भीम च दुर्योधन मध्ये गदायुद्ध प्रारंभ अभवत्। युद्ध शेषे भीमः तं उरुपरि अर्थात् दुर्योधनस्य जंघं क्षतिः अकरोत्। जंघोपरि भीमस्य गदा प्रहारम् अभवत्। ततः भूमिपरि अपतत् दुर्योधनः। तस्य प्राणः मुमुर्षु अवस्था
अभवत् ततः दुर्योधनस्य मुमुर्षु अवस्था अवस्थायां अवस्थायां ते सर्वे तत्र अन्यत्र आगच्छन्ति तत्र एकाकी एषा मुमुर्षु अवस्थायां सः भूमिपोरि पतितः भवति यदा सायंकालः आगच्छति कृपाचार्य च अस्वस्थमा तत्र आगच्छतः पश्यति दुर्योधनः प्राणविकले आर्तनादः अकुरुत् अस्वस्थमा कृपाचार्य च दुर्योधनः त्रयो मध्ये वार्तालापम् अभवत् विगत सर्वतः वृत्तान्तः दुर्योधनः अस्वस्थमाम् अवदत् शेषे इदं सायंकाले दुर्योधनः तं प्रति विश्वासः जातः अतः अस्वस्थमां सेनापतिरूपेण दुर्योधनः स्वीकृतवन्तः ततः अस्वस्थमा सेनापति भवित्वा पंचपाण्डवानां वधं करणार्थम् अपाण्डवं करणार्थं प्रतिज्ञाबद्धः भवित्वा निशाकाले यदा विजयलाभं भवित्वा पाण्डवाः सर्वे आनन्दलासेन स्वयं शयनकक्षे शयनं कुर्वन्ति तदा अस्वस्थ गुरुपुत्र द्रोणाचार्यस्य पुत्र अस्वस्थमा शयनकक्षं प्रवेश्य पंच पाण्डवस्य स्थाने अज्ञातवशतः पंच पाण्डवस्य पंचपुत्रं निधनं कृत्वा तत्र स्थानात् सः तत्र स्थानात् आगच्छति ततः सः यदा पंच पाण्डवस्य पंच पुत्रस्य पंच मस्तकाः छित्त्वा भार मध्ये दुर्योधनं समीपम् आगतः ततः तं एषः दृष्ट्वा दुर्योधनः मध्ये ग्लानिः अभवत् च अवदत् मूढः तुम भवतः महापापी आसीत् कारणं तव मध्ये किंचित ज्ञानं नास्ति कारणं एषः पंच पाण्डवानां मस्तकाः नास्ति एषः पंच पाण्डवस्य पंच पुत्राः मस्तकाः पंच पाण्डवस्य पंच
पुत्रभ्योः मस्तकाः सन्ति पश्यतु तत्र अस्वस्थमा हृदे ग्लानिः जातः सः क्षमा मार्जनम् अकरोत् ततः दुर्योधनः प्राणत्यागम् अकरोत् ततः सः स्वयं जीवनं रक्षार्थम् आत्मगोपनं करणार्थम् अस्वस्थमा व्यासदेवं समीपम् आगच्छत। अपरपक्षे यदा प्रातः अभवत् यदा उषःकालः अभवत् पञ्चपाण्डवाः द्रौपदी कुन्ती सर्वे पश्यन्ति तत्र तस्य पञ्चपुत्राः नास्ति पञ्चपुत्रेभ्योः शिराः नास्ति ततः सर्वे दुःखिताः भवन्ति। स्वयं श्रीकृष्णः किञ्चित् समयं ध्यानमग्नं भूत्वा सर्व घटनावली ज्ञात्वा सर्ववृत्तान्तः पञ्चपाण्डवानां सम्मुखे वदति। एषः अस्वस्थमा द्वारा अभवत्। अस्वस्थमा दशिः भवति। अस्वस्थमा अस्माकं पुत्रस्य दशी आसीत्। अस्माकं पुत्रस्य शिरं छेदकः आसीत्। अतः अर्जुनं वदति श्रीकृष्णः अर्जुनं वदति अर्जुनं दशी अस्वस्थमः भवति तं दण्डं प्रदानं करोतु। एषः परामर्शः श्रीकृष्णः ददाति। ततः पञ्चपाण्डवाः कपिध्वजरथे उपवेशनं कृत्वा व्यासदेवं समीपं गच्छन्ति। तत्र पञ्चपाण्डवाः अस्वस्थमां दृष्ट्वा उच्चैः स्वरे सर्वे वदन्ति सर्वे कठोरवाणीः वदन्ति अस्वस्थमापरि। ततः अस्वस्थमा स्वयं जीवनं रक्षाकरणार्थं महापन्थाः लब्धा शेषे ब्रह्मशिरा शस्त्रं स्मरणं कृत्वा अर्जुनं परि अस्य पाण्डवानां परि विनाशं कृत्वा आगच्छतु इति मन्त्रः स्मरणं कृत्वा ब्रह्मशिरा अस्त्रः प्रयोगः अकरोत्। अपरपक्षे श्रीकृष्णस्य परामर्शक्रमे अर्जुनः अपि ब्रह्मास्त्रप्रयोगः अकरोत्। अत्र ब्रह्मशिरा ब्रह्मास्त्र एकः न भिन्नः। अर्थात् ब्रह्मशिरा ब्रह्मास्त्रः कथ्यते। ब्रह्मास्त्रं ब्रह्मशिरा अपि कथ्यते। एषः सम अस्त्रः। अस्वस्थमा ब्रह्मशिरास्त्रं प्रयोगम् अकरोत्। अपरपक्षे अर्जुनः ब्रह्मास्त्र प्रयोगः अकरोत्। उभयस्य अस्त्रप्रयोगेन
समग्र पृथ्वी समग्र जनजीवनम् अस्तव्यस्तः अभवत् च सर्वजनानां सर्वप्राणिनां जीवनं संकटे संभावना भविष्यन्ति। अतः व्यासदेवः आकाशं गमनं कृत्वा उभयशस्त्रं स्वहस्ते उभयहस्ते धारणं कृत्वा अर्जुनम् उपदेशं ददाति। व्यासदेवः अर्जुनं तव ब्रह्मास्त्र प्रत्यावर्तनं करोतु। अर्जुनः तथास्तु अकरोत्, प्रत्यावर्तनम् अकरोत्, परन्तु मूढम् अशुस्तमा प्रत्यावर्तनमन्तरं तस्य हृदये नास्ति। सः प्रत्यावर्तनमन्त्रं न जानाति। सः क्षमार्जनं करोतु इति व्यासदेवं वदति अशुस्तमा। परन्तु अशुस्तमा दिशा परिवर्तन मंत्रं जानाति। अतः सः पुनः प्रतिज्ञाबद्धः अभवत्। अहं पंच पाण्डवेभ्योः मस्तकाः छेदनं मा अकरोत्, परन्तु पाण्डवस्य वंशे मा कोई पुत्रः जातः, पाण्डवस्य वंशः निपातः करोतु इति मन्त्रप्रयोग कृत्वा उत्तरं गर्भं प्रेषयति मूढ़ अशुस्तमा ब्रह्मशिरास्त्रम्। अर्थात अभिमन्यु पत्नी उत्तरा गर्भे परीक्षितः अस्ति। अतः अशुस्तमा पाण्डवस्य वंशं निपातं करणार्थं ब्रह्मशिरास्त्रं दिशा परिवर्तनं कृत्वा उत्तरागर्भं निक्षेपः करोति। परन्तु भगवान् श्रीकृष्णः हठात् तस्य सुदर्शनचक्रं प्रेषयति। सुदर्शनचक्रं परीक्षितम् उत्तरागर्भे सुरक्षितः ददाति। किञ्चित् समय परं परीक्षितः जन्मलाभः अभवत्। ततः नव शिशुः नाम भगवान् श्रीकृष्णः परीक्षितः नाम ददाति। परीक्षितः नाम नव शिशोः कर्णे उच्चारणं करोति श्रीकृष्णः वदति एषः शिशोः नाम परीक्षितः भवति। अर्थात एषः शिशोः मातृगर्भे परीक्षायां सफलं भवित्वा जन्मलाभः भवति। अर्थात अस्य नाम परीक्षितः इति श्रीकृष्णः वदति।
अपरपक्षे नव शिशुः राजा परीक्षित रूपेण परवर्ती काले महान ज्ञानी महाधर्मात्मा परायण अभवत्। एषः भावेन राजा परीक्षितस्य जन्म अभवत्। राजा परीक्षितः बहवः पुण्यात्मा आसीत् कारणं सः मातृगर्भे स्थित्वा सुदर्शनं चक्रं भगवान् विष्णुं दर्शनम् अकरोत्। ततः तस्य भाग्यः उज्ज्वलः क्रमशः अभवत् भवति च भविष्यति। अतः आगच्छतु किञ्चित् समयं महामन्त्रं नाम उच्चारणं कुर्मः। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। धन्यवादः। पुनश्चापि सर्वजनेभ्यो नमो नमः करोमि। धन्यवादः।